श्रीमङ्गलस्तोत्रम्। ॐ अस्य श्री अंगारकमहामन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः अंगारको देवता मम ऋण विमोचनार्थे अंगारकमन्त्र जपे विनियोगः। रक्तमाल्याम्बरधरः शूलशक्ति गदाधरः चतुर्भुजो मेषगतो वरदस्य धरासुतः मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च पहर्ता च सर्वदेशस्य पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोति संशयः। अंगारकमहीपुत्रो भगवान् भक्तवत्सलो नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय। रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुडोदनैः मंगलं पूजयित्वा तु मंगलाहनि सर्वदा। एकविंशति नामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः। तास्य प्रमार्जनैर्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत्। महतीं श्रियमवाप्नोति धनदेन समो भवेत्। भूमिं च लभते विद्वान् पुत्रानायुष्य विन्दति। अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमाशु विनाशय। भूमिपुत्र महातेजः स्वदेशोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि ग्रहाणार्घं नमोऽस्तु ते। श्री हनुमत स्वरमाला स्तोत्रम्। अंजना गर्भ संभूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरांश सम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उरुविगुत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये।
ह्रील्रीत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमत्कवचं गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः अभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतिकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् एतावत्कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथयमि ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत्प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्थिरात् वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः द्रष्टायुधेति अस्त्रं विनियोगः प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकाग्नः पिङ्गलीक्षणः नैऋत्यां पातु दैत्याग्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकाग्नो गमनः सर्वदा महन् ईशान्यामीशं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु
अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालीक्षणः प्रभुः। कर्णोपातिप्रकरणः स्यात् तथा शिन्यक्षसंहरः। हनुमान् मे हनुपातु नासिकाङ्घ्रमनासिजित्। चतुर्वक्त्रहरुवक्त्रं पातु दन्तानि सर्वदा। शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः। भुजो भुजायुधः पातु स्कन्धो मे सन्धिकारकः। अङ्गुली पातु रामस्य वर्णलुङ्गी अधारकः। नखान्नखायुधः पातु कङ्कणी भञ्जनस्तनौ। वक्षः पात्वश्ववक्षघ्नु महोदरहरुदरम्। केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्यस्वतिङ्गकः। उरु पात्वहितस्योरु भञ्जनोग्रामसत्वरः। स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयोः। दैत्यानां शीर्षविन्यस्तात् पादः पात्वनिसम्पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अहनि पात्वहितावध्य रात्रौ रात्रिजयाधिकः। सन्ध्यां सन्धानकारण्यां रामायणी यदत्तवान्। सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जय। जलेग्रहहर पातु वने लङ्कावनान्तकृत्। स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः। सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदलीवनमन्दिरः। हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर। रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः। चतुर्भुजो मेषगतु वरदस्य धरासुतः। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायो सर्वकामफलप्रदः। लोहितो लोहिताक्षस्य सामगानां कृपाकरः। धरात्मजः कुजो भूमौ भूमिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। सृष्टेः कर्ता च पहर्ता च सर्वदेशस्य पूजितः। एतानि कुजनामानि नित्यं यः प्रयतः पठेत्। ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः। अङ्गारकमहीपुत्रो भगवन् भक्तवत्सलो। नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय। रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुडूदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा। 21 नामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अङ्गारेण तदग्रतः।
तास्स प्रमार्जनैर्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देह ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमवाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुष्य विन्दति अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमासु विनाशय भूमिपुत्र महातेजः स्वदेशोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि ग्रहाणार्घं नमोऽस्तुते। श्री हनुमत स्वरमाला स्तोत्रम् अंजना गर्भ संभूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूतम् ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगुत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्री हनुमत कवचम् गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः अभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमोचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतिकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात्
एवं ब्रह्मात्मजं ब्रह्मन् एतावत्कथयस्व नः। कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथयामि ब्रह्मन् कवचेन समन्वितम्। इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः। श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रयी मदनुग्रह एवैष यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः। शृणुध्वं हि यथा पूर्वं सुविस्थिरात्। वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः। श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रकायीति कवचं बलवानिति योनिः द्रष्टायुधेति अस्त्रं विनियोगः। प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकाग्नः पिङ्गलीक्षणः। नैऋत्यां पातु दैत्याग्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकाग्नो गमनः सर्वदा महन्। ईशान्यामीशं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालीक्षणः प्रभुः कर्णो पातु प्रकरणः स्यात् तथा शिन्यक्षसंहरः। हनुमान् मे हनु पातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा। शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धो मे सन्धिकारकः। अङ्गुली पातु रामस्य वर्णलुङ्गी अधारकः। नखान्नखायुधः पातु कङ्कणी भञ्जनस्तनौ। वक्षः पात्वश्ववक्षघ्नु महोदरहरुदरं। केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्यस्वतिङ्गकः। उरु पात्वहितस्योरु भञ्जनोग्रामसत्वरः। स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयोः। दैत्यानां शीर्षविन्यस्तत् पादः पात्वनिसम्पदौ। यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा। रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे। अहनि पात्वहितावध्य
रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायणीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जलेग्रहहर पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतो वरदस्य धरासुतः मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च पहर्ता च सर्वदेशस्य पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अंगारकमहीपुत्रो भगवन् भक्तवत्सलो नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुडूदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः तास्स प्रमार्जनैर्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देह ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमवाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुष्य विन्दति अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमाशु विनाशय भूमिपुत्र महातेजः स्वदेशोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि ग्रहाणार्घं नमोऽस्तु ते। श्री हनुमत स्वरमाला स्तोत्रम् अंजना गर्भ संभूतम् अग्निमित्रस्य पुत्रकम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूतं ईशणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगुत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये
ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमत्कवचं गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः अभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतिकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् एतावत्कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथयमि ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत्प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्थिरात् वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रकायीति कवचं बलवानिति योनिः द्रष्टायुधेति अस्त्रं विनियोगः प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकाग्नः पिङ्गलीक्षणः नैऋत्यां पातु दैत्याग्नो
वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकाग्नौ गमनः सर्वदा महन् ईशान्यामीशं पातु पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालीक्षणः प्रभुः कर्णोपातिप्रकरणः स्यात् तथा शिन्यक्षसंहरः हनुमान् मे हनुपातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धो मे सन्धिकारकः अङ्गुली पातु रामस्य वर्णलुङ्गी अधारकः नखान्नखायुधः पातु कङ्कणी भञ्जनस्तनौ वक्षः पात्वस्ववक्षघ्नु महोदरहरुदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्वतिङ्गकः उरु पात्वहितस्योरु भञ्जनोग्रामसत्वरः स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयोः दैत्यानां शीर्षविन्यस्तात् पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अहनि पात्वहितावध्य रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायानि यदत्तवान् सङ्ग्रामे तु महामोहान् सर्वदा सर्वतो जय जलेग्रहहरः पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः सङ्ग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतु वरदस्य धरासुतः मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूमिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च पहर्ता च सर्वदेशस्य पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अङ्गारकमहीपुत्रो भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं
ऋणमासु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुडूर्धनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा 21 नामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अङ्गारेण तदग्रतः तास्स प्रमार्जनैर्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देह ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमवाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुष्य विन्दति अंगारकमहि पुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमासु विनाशय भूमिपुत्र महातेजः स्वदेशोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि ग्रहाणार्घं नमोऽस्तुते। श्री हनुमत स्वरमाला स्तोत्रम् अंजना गर्भ संभूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूतं ईशणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगुत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्री हनुमत कवचम् गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः अभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमोचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं
तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमति विक्रमं जगदुत्तमं त्वामृतिकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् एतावत्कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथयामि ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रयी मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत्प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्थिरात् वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रकायीति कवचं बलवानिति योनिः द्रष्टायुधेति अस्त्रं विनियोगः प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकाग्नः पिङ्गलीक्षणः नैऋत्यां पातु दैत्याग्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकाग्नो गमनः सर्वदा महन् ईशान्यामीशं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालीक्षणः प्रभुः कर्णोपातिप्रकरणः स्यात् तथा शिन्यक्षसंहरः हनुमान् मे हनुपातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलद्रष्टार्जितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धो मे सन्धिकारकः अङ्गुली पातु रामस्य वर्णलुङ्गी अधारकः नखान्नखायुधः पातु कङ्कणी भञ्जनस्तनौ वक्षः पात्वस्ववक्षघ्नु महोदरहरुदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्वतिङ्गकः उरु पात्वहितस्योरु भञ्जनोग्रामसत्वरः
स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयोः दैत्यानां शीर्षविन्यस्तात् पादः पात्वनिशम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अहनिपात्वहितावध्य रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायानि यदत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जलेग्रहहर पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतो वरदस्य धरासुतः मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूमिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च पहर्ता च सर्वदेशस्य पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अङ्गारकमहीपुत्रो भगवन् भक्तवत्सलो नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुडोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अङ्गारेण तदग्रतः तास्य प्रमार्जनैर्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देह ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमवाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुष्य विन्दति अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमाशु विनाशय भूमिपुत्र महातेजः स्वदेशोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि ग्रहाणार्घं नमोऽस्तु ते। श्री हनुमत स्वरमाला स्तोत्रम् अंजना गर्भ संभूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांश सम्भूतं ईशणारहितं हरिं नमामि रामदूतं तं
सर्वकार्यार्थसिद्धये उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगुत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालीन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीहनुमत्कवचं गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः अभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतिकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् एतावत्कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथयमि ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत्प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्थिरात् वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं
बलवानिति योनिः द्रष्टायुधीति अस्त्रां विनियोगः प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकाग्नः पिङ्गलीक्षणः नैऋत्यां पातु दैत्याग्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकाग्नो गमनः सर्वदा महन् ईशान्यामीशं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा। त्रिशिरोघ्नः शिरः पातु भालं भालीक्षणः प्रभुः कर्णोपातिप्रकरणः स्यात् तथा शिन्यक्षसंहरः हनुमान् मे हनुपातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरुवक्त्रं पातु दन्तानि सर्वदा शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धो मे सन्धिकारकः अङ्गुली पातु रामस्य वर्णलुङ्गी अधारकः नखान्नखायुधः पातु कङ्कणी भञ्जनस्तनौ वक्षः पात्वस्ववक्षघ्नु महोदरहरुदरम् केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्वतिङ्गकः उरु पात्वहितस्योरु भञ्जनोग्रामसत्वरः स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयोः दैत्यानां शीर्षविन्यस्तात् पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अहनि पात्वहितावध्य रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायणीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जलेग्रहहर पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतु वरदस्य धरासुतः मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षस्य सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च पहर्ता च
सर्वदेशस्य पूजितः। एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः। अंगारकमहीपुत्रो भगवान् भक्तवत्सलो नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय। रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुडूदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा। एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः। तास्य प्रमार्जनैर्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देह ऋणान्मुक्तः सुखी भवेत्। महतीं श्रियमवाप्नोति धनदेन समो भवेत्। भूमिं च लभते विद्वान् पुत्रानायुष्य विन्दति। अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमाशु विनाशय। भूमिपुत्र महातेजः स्वदेशोद्भव पिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि ग्रहाणार्घं नमोऽस्तु ते। श्री हनुमत स्वरमाला स्तोत्रम्। अंजना गर्भ संभूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरांश सम्भूतं ईशणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदधिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उरुविगुत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औत्सुक्यमात्रकालीन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। श्री हनुमत कवचम्। गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं
वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः अभ्यागम्य वसिष्ठां तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृतिकः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्मन् एतावत्कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रयी मदनुग्रह एवैष यां ब्रूहि परमर्षयः एतत्प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्टोऽहमशेषतः शृणुध्वं हि यथा पूर्वं सुविस्थिरात् वसिष्ठ उवाच ॐ अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः श्रीहनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्रीहनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः द्रष्टायुधेति अस्त्रं विनियोगः प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकाग्नः पिङ्गलीक्षणः नैऋत्यां पातु दैत्याग्नो वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकाग्नो गमनः सर्वदा महन् ईशान्यामीशं पातु यत्नेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः ॐ श्री हनुमते महापराक्रमाय सर्वकार्याणि इमानि मम साधय ह्रूं ह्रूं फट् स्वाहा त्रिशिरोघ्नः शिरः पातु भालं भालीक्षणः प्रभुः कर्णोपातिप्रकरणः स्यात् तथा शिन्यक्षसंहरः हनुमान् मे हनुपातु नासिकाङ्घ्रमनासिजित् चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलद्रष्टाजितः पातु जिह्वायां दैत्यजिह्वः भुजो भुजायुधः पातु स्कन्धो मे सन्धिकारकः अङ्गुली पातु रामस्य वर्णलुङ्गी अधारकः नखान्नखायुधः पातु कङ्कणी भञ्जनस्तनौ वक्षः पात्वस्ववक्षघ्नु महोदरहरुदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः
नाभिं पातु सदा पद्म नाभस्य निजशक्तिमान् पृष्ठां पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्वतिङ्गकः उरुपात्वहितस्योरु भञ्जनुग्रामसत्वरः स्थूलं जङ्घाख्यसंहार पातु मे जङ्घयोर्दयोः दैत्यानां शीर्षविन्यस्तात् पादः पात्वनिसम्पदौ यत्नेन सर्वकर्माणि मर्मज्ञः पातु सर्वदा रक्तरोमाह्वयध्वंसी रोमकूपानि पातु मे अहनिपात्वहितावध्य रात्रौ रात्रिजयाधिकः सन्ध्यां सन्धानकारण्यां रामायणीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जलेग्रहहर पातु वने लङ्कावनान्तकृत् स्थले भीमाग्रजः पातु गिरो गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामीह मुनीश्वर।